एकादशस्कन्धः अथ षष्ठोऽध्यायः। रागं भूपालम्। श्रीशुक उवाच। अथ ब्रह्मात्मजैर्देवैः प्रजेशैरावृतोऽभ्यगात् भवश्च भूतभव्येषु ययो भूतगणैर्वृतः इन्द्रो मरुद्भिर्भगवानादित्या वसवोऽश्विनौ ऋभवो अङ्गिरसो रुद्रा विश्वे साध्याश्च देवताः गन्धर्वाप्सरसो नागाः सिद्धचारणगुह्यकाः ऋषयः पितरश्चैव सविद्याधर किन्नराः द्वारकामुपसञ्जग्मुः सर्वे कृष्णदिदृक्षवः वपुषा येन भगवान् नरलोकमनोरमः यशो वितेने लोकेषु सर्वलोकबलापहम् तस्या विभ्राजमानायां समृद्धाया महर्दिभिः यचक्षता वितृप्ताक्षागा दृष्टम् अद्भुतदर्शनम् स्वर्गोद्यानोपगैर्माल्यैः चादयन्तो यदुत्तमम् गीर्भिः चित्रपदार्ताभिः तुष्टुवुः जगदीश्वरम् देवाऊचुः नतास्पते नाथपदारविन्दम् बुद्धीन्द्रियः प्राणमनो वचोभिः यच्चिन्त्यतेऽन्तर्हृदि भावयुक्तैः मुमुक्षुभिः कर्ममयोरुपाशात् त्वम् मायया त्रिगुणयात्मनि दुर्विभाव्यम् व्यक्तं सृजसि अवसि लुम्पसि तद्गुणस्तः नैतेर्भवान् अजितकर्म विरज्यते वै यत्स्वे सुखे अव्यवहिते विरतो न वद्यः शुद्धर्णां न तु तथेद्य दुराशयानां विद्यासुदाध्ययनदानतपक्रियाभिः सत्त्वात्मनां ऋषभतेशसि प्रवृद्ध सच्छ्रद्धया श्रवणसम्भृतया यथा स्यात् स्यानस्तवाङ्घ्रिर् अशुभाशय धूमकेतुः क्षेमाय यो मुनिभिरार्द्यहृतो ह्यमानः यस्तात्मतैः समविभूतय आत्मवद्भिः यूहेर्चितः सवनशः स्वरति क्रमाय यश्चिन्त्यते प्रयतपाणिविरध्वराग्नौ त्रय्यानिरुक्तविधिनेशः विर्गृहीत्वा अध्यात्मयोग उत योगिभिरात्ममायां जिज्ञासुभिः परमभागवतैः परीष्टः परियुष्टया तव विभो वनमालयेयम् संस्पर्धिनी भगवती प्रतिपन्ने वक्ष्रीः यः सुप्रतीपम् सुप्रणीतम् अमुयार्गणमाददन्नो भूयात् सदाङ्घ्रिरशुभाशय धूमकेतुः केतुः त्रिविक्रमयुतः त्रिपतत्पताकः यस्ते भयाभयकरोऽसुरदेव चम्बोः स्वर्गाय साधुषु कलेषु इतराय भूमन् पादः पुनातु भगवन् भजताम् अघम् नः नस्योतगावैव यस्य वशे भवन्ति ब्रह्मादयः तनुभृतो मितुरद्यमानाः कालस्य ते प्रकृतिपूरुषयोः परस्य शम्नस्तनोतु चरणः पुरुषोत्तमस्य अस्यासि हेतुहृदयस्थिति संयमानामव्यक्तजीवमहतामपि कालमाहुः सोऽयं तृणाभिरखिलापतये प्रवृत्तः कालो गभीररय उत्तमपूरुषस्त्वम् त्वत्तः पुमान् समधिगम्य यया स्ववीर्यम् दत्ते महान्तमिव गर्भममोघवीर्यः सोऽयं तयानुगत आत्मन अण्डकोशम् हैमं ससर्ज बहिरावरणैरुपेतम् तत्तस्तुषश्च जगतश्च भवानधीशो यन्मायया उक्तगुणविक्रिययोपनीतान् अर्थाञ्जुषन्नपि हृषीकपतेन लिप्तो एन्ये स्वतः परिहृतादपि बिभ्यति स्म स्मायावलोकलवदर्शे दर्शितभावहारी भ्रूमण्डल प्रहितसौरतमन्त्रशौण्डैः पत्यस्तु षोडशसहस्रमनङ्गबाणैः यस्येन्द्रियं विमतितुं करणैर्न विद्यः विभ्यस्तवामृतकथोदवः त्रिलोक्याः पादावने च सरितः शमलानि हन्तुम् आनुश्रवं श्रुतिभिरङ्घ्रिजमङ्गसङ्गैः तीर्थद्वयं सुचिरदस्त उपस्पृशन्ति बादरायणिरुवाच इति अविष्टूय विबुधैः स ईशः शतदृहरिम् अभ्यभाषत गोविन्दं प्रणम्याम्बरमाश्रितः ब्रह्म उवाच भूमेर्भारावताराय पुरा विज्ञाविदः प्रभो त्वम् अस्माभिः अशेषात्पन्न तथैवोपपादितम् धर्मश्च स्थापितः सत्सु सत्यसन्देषु वै त्वया कीर्तिस्तदिक्षु विक्षिप्ता सर्वलोकबलापः अवतीर्यदोर्वंशे बिभ्रद्रूपमनुत्तमम्
कर्माणि उद्धाम वृत्तानि हिताय जगतो कृताः यानि ते चरितानीश मनुष्याः दादवः खलु शृण्वन्तः कीर्तयन्तश्च तरिष्यन्ति अञ्जसा तमः यदुवंशेऽवतीर्णस्य भवतः पुरुषोत्तम शरच्चदं व्यतीयाय पञ्चविंशाधिकं प्रभो न अधुना ते अखिलाधार देव कार्यावदेशितम् कुलं च विप्रशापेन नष्टप्रायम् अभूदिदम् ततस्वधाव परमं विशस्य यदि मन्यसे सलोका लोकपालान्नः पाहि वैकुण्ठकिङ्करान् श्रीभगवानुवाच अवधारितमे तन्मे दात विबुधेश्वर कृतं वक्कार्यमखिलं भूमेर्भारोऽवतारितः तदिदं यादवकुलं वीर्यशौर्यश्रियोदतं लोकं जिगृक्षद्वृद्धं मे वेल एव महार्णवः यदि असंहृत्य तृप्तानामिदूना विपुलं कुलं कन्तास्मि अनेन लोकोऽयम् उद्वेलेन विनङ्क्षति इदानीं नाश आरब्धः कुलस्य द्विजशापदः यास्यामि भवनं ब्रह्मण्येतदन्ते तवानक श्रीशुक उवाच इत्युक्तो लोकनाथेन स्वयंभूः प्रणिपत्यतम् सह देवगणैः देवः सुधाम समपद्यत अथ तस्या महोत्पातान् द्वारवत्यान् समुत्थितान् विलोक्य भगवानाः यदुवृद्धान् समागतान् श्रीभगवानुवाच एते वै सुमहोत्पाता व्युत्तिष्ठन्ति सर्वदः शापश्च न कुलस्यासीत् ब्राह्मणेभ्यो दुरत्ययः समस्तव्यं मिहास्माभिः जीविषुभिरार्यकाः प्रभासं सुमहत् पुण्यं यास्यामो अद्यैव माचिरम् यत्र स्नात्वा दक्षशापाते गृहीतो यक्ष्मणोऽनुराट् विमुक्तः किल्बिषात् सद्यः बेजे भूय कलोदयम् अयं च तस्मिन्नाप्लुत्य तर्पयित्वा पितॄन् सुरान् बोधयित्वा इषिजो विप्रान् नानागुणवनावतान्तसा तेषु दानानि पात्रेषु श्रद्धयो अप्त्वा महान्ति वै वृजिनानि करिष्यामो दानैर्नौभिरिवार्णवम् श्रीशुक उवाच एवं भगवतादिष्टा यादवाः कुलनन्दन गन्तुं कृतधियस्तीर्थं चिन्तनान् समयुयुजन् तन्निरीक्ष्य उद्धवो राजन् श्रुत्वा भगवदोदितं दृष्ट्वा अरिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विविक्तोपसङ्गम्य जगदामीश्वरेश्वरं प्रणम्य शिरसा पादौ प्राञ्जलिः तम् अभाषत उद्धव उवाच देवदेवेशा योगेशा पुण्यश्रवणकीर्तना संहृत्ये तत्कुलं नूनं लोकं सन्त्यक्ष्यते भवान् विप्रशापं समर्थोऽपि प्रत्यहन्न यदीश्वरः ताहं तवाङ्घ्रिकमलं क्षणार्धमपि केशव त्यक्तुं समुत्सहेनादास्वदामनय मामपि तव विक्रीडितं कृष्णानृणां परममङ्गलं कर्णपीयूषमास्वाद्य त्यजति अन्यत्पृगां जनः शय्यासनाटनस्थानक्रीडाशनादिषु कथं त्वा प्रियमात्मानं वयं भक्ताः त्यजेमहि त्वयोपमुक्तस्वर्गन्धवासोऽलङ्कारचर्चिताः उच्छिष्टभोजिनो दासाः तव वायां जहेमहि वातर्शनायर्षयः श्रमणा ऊर्ध्वमन्तिनः ब्रह्मा किं दामते यान्ति शान्ता सन्न्यासिनो मलाः वयं तु इह महायोगिन् प्रबद्धः कर्मवर्तसु त्वद्वार्तया दरिष्यामः तावकैः दुस्तरं तमः स्मरन्तः कीर्तयन्तस्ते कृतानि गदितानि च प्रत्युत्स्मिते क्षणश्वेली यन्नुलोकविडम्बनं श्रीशुक उवाच एवं विज्ञापितो राजन् भगवान् देवकी सुतः एकान्तिनं प्रियं नृत्यम् उद्धवं समभाषत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे षष्ठोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।